श्रीरामस्तोत्रम् अगणितगुणमप्रमेयमाद्यम् सकलजगत्स्थितिसंयमादिहेतुम् उपरमपरमम् परात्मभूतम् सततमहम् प्रणतोऽस्मि रामचन्द्रम् अगणितगुणमप्रमेयमाद्यम् सकलजगत्स्थितिसंयमादिहेतुम् उपरमपरमम् परात्मभूतम् सततमहम् प्रणतोऽस्मि रामचन्द्रम् निरवधिसुखमिन्दिराकटाक्षम् क्षपितसुरेन्द्रचतुर्मुखादिदुःखम् नरवरमनिशम् नतोऽस्मि रामम् वरदमहम् वरचापबाणहस्तम् त्रिभुवनकमनीयरूपमीड्यम् रविशतभासुरमीहितप्रदानम् शरणदमनिशम् सुरागमूले कृतनिलयम् रघुनन्दनम् प्रपद्ये भवविपिनदवाग्निनामधेयम् भवमुखदैवतदैवतम् दयाळुम् दनुजपतिसहस्रकोटिनाशम् रवितनया सदृशम् हरिम् प्रपद्ये अविरतभवभावनातिदूरम् भवविमुखैर्मुनिभिः सदैव दृश्यम् भवजलधिसुतारणाङ्घ्रिपोतम् शरणमहम् रघुनन्दनम् प्रपद्ये गिरिशगिरिसुता मनोनिवासम् गिरिवरधारिणमीहिताभिरामम् सुरवरदनुजेन्द्रसेविताङ्घ्रिम् सुरवरदम् रघुनायकम् प्रपद्ये परधनपरदारवर्जितानाम् परगुणभूतिषु तुष्टमानसानाम् परहितनिरतात्मनाम् सुसेव्यम् रघुवरमम्बुजलोचनम् प्रपद्ये स्मितरुचिरविकासिताननाब्जम् अतिसुलभम् सुरराजनीलनीलम् सितजलरुहचारुनेत्रशोभम् रघुपतिमीश गुरोर्गुरुम् प्रपद्ये हरिकमलजशम्भुरूपभेदात् त्वमिह विभासि गुणत्रयानुवृत्तः रविरिव जलपूरितोदपात्रेषु अमरपतिस्तुतिपात्रमीशमीडे रतिपतिशतकोटिसुन्दराङ्गम् शतपथगोचरभावनाविदूरम् यतिपतिहृदये सदा विभातम् रघुपतिमार्तिहरम् प्रभुम् प्रपद्ये इत्येवम् स्तुवतस्तस्य प्रसन्नोऽभूत् रघूत्तमः उवाच गच्छ भद्रम् ते मम विष्णोः परमम् पदम् शृणोति य इदम् स्तोत्रम् लिखेद्वा नियतः पठेत् स याति मम सारूप्यम् मरणे मत्स्मृतिम् लभेत् इति राघवभाषितम् तदा श्रुतवान् हर्षसमाकुलो द्विजः रघुनन्दनसाम्यमास्थितः प्रययौ ब्रह्मसुपूजितम् पदम्। श्रीरामस्तोत्रम् अगणितगुणमप्रमेयमाद्यम्
सकलजगत्स्थितिसंयमाद्यम् सकलजगत्स्थितिसंयमादिहेतुम् उपरमपरमं परात्मभूतम् सततमहं प्रणतोऽस्मि रामचन्द्रम् अगणितगुणमप्रमेयमाद्यम् सकलजगत्स्थितिसंयमादिहेतुम् उपरमपरमं परात्मभूतम् सततमहं प्रणतोऽस्मि रामचन्द्रम् निरवधिसुखमिन्दिराकटाक्षम् क्षपितसुरेन्द्रचतुर्मुखादिदुःखम् नरवरमनिशं नतोऽस्मि रामम् वरदमहं वरचापबाणहस्तम् त्रिभुवनकमनीयरूपमीड्यम् रविशतभासुरमीहितप्रदानम् शरणदमनिशं सुरागमूले कृतनिलयं रघुनन्दनं प्रपद्ये भवविपिनदवाग्निनामधेयम् भवमुखदैवतदैवतं दयाळुम् दनुजपतिसहस्रकोटिनाशम् रवितनया सदृशं हरिं प्रपद्ये अविरतभवभावनातिदूरम् भवविमुखैर्मुनिभिः सदैव दृश्यम् भवजलधिसुतारणाङ्घ्रिपोतम् शरणमहं रघुनन्दनं प्रपद्ये गिरिशगिरिसुता मनोनिवासम् गिरिवरधारिणमीहिताभिरामम् सुरवरदनुजेन्द्रसेविताङ्घ्रिम् सुरवरदं रघुनायकं प्रपद्ये परधनपरदारवर्जितानां परगुणभूतिषु तुष्टमानसानां परहितनिरतात्मनां सुसेव्यम् रघुवरमम्बुजलोचनं प्रपद्ये स्मितरुचिरविकासिताननाब्जम् अतिसुलभं सुरराजनीलनीलम् सितजलरुहचारुनेत्रशोभम् रघुपतिमीशगुरोर्गुरुं प्रपद्ये हरिकमलजशम्भुरूपभेदात् त्वमिह विभासि गुणत्रयानुवृत्तः रविरिव जलपूरितोदपात्रेषु अमरपतिस्तुतिपात्रमीशमीडे रतिपतिशतकोटिसुन्दराङ्गम् शतपथगोचरभावनाविदूरम् यतिपतिहृदये सदा विभातम् रघुपतिमार्तिहरं प्रभुं प्रपद्ये इत्येवं स्तुवतस्तस्य प्रसन्नोऽभूत् रघूत्तमः उवाच गच्छ भद्रं ते मम विष्णोः परमं पदम् शृणोति य इदं स्तोत्रम् लिखेद्वा नियतः पठेत् स याति मम सारूप्यम् मरणे मत्स्मृतिं लभेत् इति राघवभाषितं तदा श्रुतवान् हर्षसमाकुलो द्विजः रघुनन्दनसाम्यमास्थितः प्रययौ ब्रह्मसुपूजितं पदम्